श्रीमद् वाल्मीकि रामायणं सुंदरकांडं सर्गवन दशकं 9। आपाते पक्षिसंघानां पक्षिराजैवव्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पांडुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिनाकृष्यमानानि महाभ्रानि च काशिरे प्रविशन्न ब्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चंद्रमा इव लक्ष्यते प्लवमानं तु तं दृष्ट्वा प्लवंगं त्वरितं तथा ववशु पुष्पवर्षाणि देवगन्धर्वधानवाः ततापनहितं सूर्यः प्लवन्तं वानरोत्तमं शिशेवे च तथा वायु रामकार्यात्तसिद्धये ऋषयस्तुष्टुश्चैव प्लवमानं विहायसा जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसं नागाश्च तुष्टुपुर्यक्षा रक्षांसि विबुधाः खगा प्रेक्ष सर्वे कपिवरं सहसा विगतक्लमं तस्मिन् प्लवगसार्धूले प्लवमाने हनुमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहम् इक्ष्वाकुनाधेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायं नावसीदितुमर्हति।